पुरुष सूक्तं प्रारंभः। हरि ओम तच्चं योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं स्यं नो अस्तु द्विपदे स्यं चतुष्पदे ओम शांति शांति शांति। ओम सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् स भूमिं विश्वतो वृत्वा अर्घ्यदिष्टदशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वस्येशानः यदन्येनातिरोहति। पुरुष सूक्तं प्रारंभः। हरि ओम तच्चं योरावृणीमहे गातुं यज्ञाय गातुं यज्ञ